नमस्कार दोस्तों, मैं पंडित श्रीकांत श्री भक्ति ज्ञान चैनल पर आपका स्वागत करता हूं। नवरात्रि के इस पावन अवसर पर मैं लेकर आया हूं श्री दुर्गा अष्टोत्तर शतनाम स्तोत्रम। तो चलिए शुरू करते हैं। ओम श्री दुर्गायै नमः। श्री दुर्गा अष्टोत्तर शतनाम स्तोत्रम। ईश्वर उवाच, शतनाम प्रवक्ष्यामि शृणुष्व कमलानने, यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ॐ सती साध्वी भवप्रीता भवानी भवमोचिनी, आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी, पिनाकधारिणी चित्रा चण्डघण्टा महातपाः, मनोबुद्धिरहंकारा चित्तरूपा चिताचितिः, सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी, अनंता भाविनी भाव्या भव्या भव्या सदा गतिः। शंकर जी पार्वती जी से कहते हैं, कमलाननी, अब मैं अष्टोत्तर शतनाम का वर्णन करता हूँ, सुनो। जिसके प्रसाद पाठ या श्रवण मात्र से परम साध्वी भगवती दुर्गा प्रसन्न हो जाती है। ओम सती साध्वी भवप्रीत, भवप्रीता अर्थात भगवान शिव पर प्रीति रखने वाली, भवानी भवमोचिनी, भवमोचिनी अर्थात संसार बंधन से मुक्त करने वाली, आर्या दुर्गा जया आद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंडघंटा, चंडघंटा अर्थात प्रचंड स्वर से घंटानाद करने वाली, महातपा, महातपा अर्थात भारी तपस्या करने वाली, मन, मन अर्थात मनन शक्ति, बुद्धि, बुद्धि अर्थात बोध शक्ति, अहंकारा, अहंकारा अर्थात अहंता का आश्रय, रूपा पिता, चिति, चिति अर्थात चेतना, सर्व मंत्रमयी सत्ता, सत्ता अर्थात सत्स्वरूप, सत्यानंद स्वरूपिणी, अनंता, अनंता अर्थात जिसके स्वरूप का कहीं अंत नहीं, भाविनी, भाविनी अर्थात सबको उत्पन्न करने वाली, भाव्या, भाव्या अर्थात भावना एवं ध्यान करने योग्य, भव्या, भव्या अर्थात कल्याण रूपा, अभव्या जिससे बढ़कर भव्य कहीं है नहीं, सदागति, शांभवी देवमाता च चिंतारत्नप्रिया सदा, सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी, अपर्णानेकवर्णा च पाटला पाटलावती, पट्टांबर परिधाना सकलमञ्जीररञ्जिनी। अमेयविक्रमा क्रूरा सुन्दरी सुरसुन्दरी। वनदुर्गा च मातङ्गी मतङ्गमुनिपूजिता। ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा। चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृति। विमलोत्कर्षिणी ज्ञाना प्रिया नित्या च बुद्धिदा। बहुला बहुलप्रेमा सर्ववाहनवाहना। निशुम्भशुम्भहननी महिषासुरमर्दिनी। मधुकैटभहन्त्री च चण्डमुण्डविनाशिनी। सर्वासुरविनाशा च सर्वदानवघातिनी। सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा। शाम्भवी। शाम्भवी अर्थात शिवप्रिया, देवमाता, चिंता, रत्नप्रिया, सर्वविद्या, दक्ष कन्या, दक्ष यज्ञ विनाशिनी, अपर्णा। अपर्णा अर्थात तपस्या के समय पत्ते को भी न खाने वाली। अनेक वर्णा अर्थात अनेक रंगों वाली। पाटला। पाटला अर्थात लाल रंग वाली। पाटलावती। पाटलावती अर्थात गुलाब के फूल या लाल फूल धारण करने वाली। पट्टांबर परिधाना, रेशमी वस्त्र पहनने वाली। कलमंजीर रंजिनी। कलमंजीर रंजिनी अर्थात मधुर ध्वनि करने वाले मंजीर को धारण करके प्रसन्न रहने वाली। अमेय विक्रमा अर्थात असीम पराक्रम वाली। क्रूरा। क्रूरा अर्थात दैत्यों के प्रति कठोर। सुंदरी, सुर सुंदरी, वन दुर्गा, मातंगी, मतंग मुनि पूजिता, ब्राह्मी, माहेश्वरी, ऐन्द्री, कौमारी, वैष्णवी, चामुंडा, वाराही, लक्ष्मी, पुरुषाकृति, विमला, उत्कर्षणी, ज्ञाना, प्रिया, नित्या, बुद्धिदा, बहुला, बहुल प्रेमा, सर्ववाहन वाहना, निशुंभ शुंभ हननी, महिषासुरमर्दिनी, मधुकैटभहंत्री, चंडमुंड विनाशिनी, सर्वासुर विनाशा, सर्वदानवघातिनी, सर्वशास्त्रमयी सर्वास्त्रधारिणी, अनेकशस्त्रहस्ता च अनेकास्त्रधारिणी, कुमारी चैककन्या च कैशोरी युवती यतिः, अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा, महोदरी मुक्तकेशी घोररूपा महाबला, अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी, नारायणी भद्रकाली विष्णुमाया जलोदरी, शिवदूती कराली च अनंता परमेश्वरी, कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी। यैदं प्रपठेन्नित्यं दुर्गानां शताष्टकम्। नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धन्यं धान्यं सुतं जायां अयं हस्तिनमेव च। चतुर्वर्गं तथा चान्ते लभेन्मुक्तिं च शाश्वतीम्। अनेक शस्त्रहस्ता अनेकास्त्रधारिणी कुमारी एककन्या कैशोरी युवती यति अप्रौढ़ा प्रौढ़ा वृद्धमाता बलप्रदा महोदरी मुक्तेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली अनंता अनंतार्थात विनाशरहिता परमेश्वरी कात्यायनी सावित्री प्रत्यक्षा ब्रह्मवादिनी। देवी पार्वती जो प्रतिदिन दुर्गा जी के इस अष्टोत्तर नाम का पाठ करता है, उसके लिए तीनों लोकों में कुछ भी असाध्य नहीं है। वह धन, धान्य, पुत्र, स्त्री, घोड़ा, हाथी, धर्म आदि चार पुरुषार्थ तथा अंत में सनातन मुक्ति भी प्राप्त कर लेता है। कुमारीं पूजित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नाम शताष्टकम्। तस्य सिद्धिर्भवेद्देवी सर्वैः सुरवरैरपि। राजानो दासतां यान्ति राज्यश्रियं वाप्नुयात्। गोरोचनालक्तक कुङ्कुमेन सिन्धूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधानाविधिज्ञो भवेत् सदा धार्यते पुरारिः। भौमावश्या निशामग्रे चन्द्रे सद्भिषां गते। विलिख्य प्रपठेत् अस्तोत्रं स भवेत् सम्पदां पदम्। इति श्री विश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम्। कुमारी का पूजन और देवी सुरेश्वरी का ध्यान करके पराभक्ति के साथ उसका पूजन करें और अष्टोत्तर शतनाम का पाठ आरंभ करें। देवी जो ऐसा करता है उसे सर्वश्रेष्ठ देवताओं से भी सिद्धि प्राप्त होती है। राजा उसके दास हो जाते हैं, वह राज्य लक्ष्मी को प्राप्त कर लेता है। गोरोचन, लाक्षा, कुमकुम, सिंदूर, कपूर, घी अथवा दूध, चीनी और मध, इन वस्तुओं को एकत्र करके इनसे विधि पूर्वक यंत्र लिखकर जो विधिज्ञ पुरुष सदा उस यंत्र को धारण करता है वह शिव के तुल्य मोक्ष रूप हो जाता है। भौमवती अमावस्या की आधी रात में जब चंद्रमा सद्भिषा नक्षत्र में हो उस समय इस स्तोत्र को लिखकर जो इसका पाठ करता है वह संपत्तिशाली होता है। यहीं पर हम वीडियो को विराम देंगे। अब मिलेंगे फिर अगले वीडियो में। तब तक के लिए श्री दुर्गायै नमः।